सर्वेभ्यः नमस्कारः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवति सदा। वयम् अद्य वर्गस्य द्वितीयदिने स्मः। ह्यः अस्माभिः 4 श्लोकाः अधीताः पठिताः। अजरामरवत् प्राज्ञो इति एकः श्लोकः अग्रे नयाम्यहम्। द्वितीयः अत्यन्तकोपः कटुका च वाणी। तृतीयम् अनभ्यासेन वेदानाम् आचार्यस्य च वर्जनात्। चतुर्थम् अनभ्यासे विषं विद्या इति। एवं 4 श्लोकाः पठिताः। अन्ते बहूनां कदाचित् सन्देहः वा अथवा प्रश्नः, तदर्थम् अवसरः अल्पः आसीत्, समयः स्वल्पः आसीत्। अद्य वयं चिन्तयितुं शक्नुमः, सर्वे प्रष्टुम् अर्हन्ति। स्वागतम्। अद्य वयं 5मं श्लोकं पठामः। अनारोग्यम् अनायुष्यम् अस्वर्ग्यं चाति भोजनम् अपुण्यं लोकविद्विष्टं तस्मात् तत्परिवर्जयेत्। सामान्यतः अत्र सर्वे श्लोकाः अपि अनुष्टुप् छन्दसि सन्ति, अत्यन्तं सरलाः श्लोकाः सन्ति। पुनरपि पठामि। अनारोग्यम् अनायुष्यम् अस्वर्ग्यं च अतिभोजनम् अपुण्यं लोकविद्विष्टं तस्मात् तत् परिवर्जयेत्। पदविभागः अनारोग्यम् अनायुष्यम् अस्वर्ग्यं। तत्र अनारोग्यम् अत्र अतः एवं पदविभागः अत्र सुष्ठु कृत्वा दत्तः। एवम् अनारोग्य मनायुष्य इति न पठनीयम्। मनायुष्य इति न पठनीयम्। अनारोग्यम् अनायुष्यम् अस्वर्ग्यं च अतिभोजनम्। अत्र सन्धिः अस्ति, सवर्णदीर्घसन्धिः। च अतिभोजनम् अपुण्यं लोकविद्विष्टं तस्मात् तत् परिवर्जयेत्। इदानीं वयम् अन्वयं पश्यामः। अतिभोजनम् अत्यन्तं सरलमस्ति। तत्र पदे एव ज्ञायते। अधिकं खादामः, अधिकं भक्षणं कुर्मः, तद् अतिभोजनम्। अधिकं भुञ्ज्महे, अतिभोजनम् इति उच्यते। अतिभोजनं तत्र कंसे ब्राकेट् मध्ये अतिभोजनेन इति लिखितम् अस्ति। अतिभोजनेन इति तात्पर्यम्। अतिभोजनं किं किं करोति? अतिभोजनं वस्तुतः तद् विशेषणं भवति। अतः अतिभोजनं किं करोति इति तात्पर्यं। तत्र अतिभोजनेन इति अर्थः तत्र ऊह्यः। अतिभोजनम् अनारोग्यम् अनायुष्यम् अस्वर्ग्यम् अपुण्यं लोकविद्विष्टं च। लोकविद्विष्टम् इति एकमेव पदं च भवति इति। तत्र किम् इति भवति इति क्रियापदं श्लोके नास्ति। अस्माभिः अध्याहारः करणीयः। यः मया उक्तं यद् नास्ति तत् वयं स्थापयामः एकं क्रियापदं, तस्य अध्याहारः इत्युच्यते। भवति तस्मात् तत् परिवर्जयेत्। अतः तस्मात् इत्युक्ते अतः, तत् परिवर्जयेत् इत्युक्ते त्यक्तव्यम् इति अर्थः। अतिभोजनं किं किं करोति? अतिभोजनम् अनारोग्यम्, अतिभोजनम् अनायुष्यम्, अतिभोजनम् अस्वर्ग्यम्, एवम् अपुण्यम्। एतानि सर्वाणि विशेषणरूपेणापि भवितुम् अर्हन्ति। लोकविद्विष्टं च। लोकविद्विष्टम् इत्युक्ते जनाः न इच्छन्ति। लोकः इत्युक्ते अत्र एवं जनाः इति तात्पर्यम्। जनाः सहजतया तद् न इच्छन्ति, अतिभोजनं कर्तुम् इच्छन्ति, किन्तु अनारोग्यम् अनायुष्यं को वा इच्छति? कोऽपि न इच्छति। लोकविद्विष्टं च अस्ति। अतः तस्मात् अतः तत् परिवर्जयेत्। तत् किं करणीयं? त्यक्तव्यं। केन त्यक्तव्यं? सर्वैः इत्यर्थः। अथवा परिवर्जयेत् इति एकवचनमस्ति, जनाः। यः कोऽपि जनः तत् त्यक्तव्यं, तेन त्यक्तव्यं, त्यजेत् इत्यर्थः। अस्वर्ग्यम् इत्युक्ते नरकम् इति कठिनपदार्थः अस्ति। अपुण्यं न पुण्यम् अपुण्यं तनाम पापं। परिवर्जयेत् त्यजेत् इति विधिलिङ् लकारः, प्रथमपुरुषः, एकवचनं। पुनरपि एकवारं वदामि। अतिभोजनम् अनारोग्यम् अस्वर्ग्यम् अतिभोजनम् अनारोग्यम् अनायुष्यम् अस्वर्ग्यं च
च अपुण्यं लोकविद्विष्टं भवति तस्मात् तत् परिवर्जेत अतः तत् त्यक्तव्यम् इति भावः। अत्र भावार्थं पश्यामः। अतिभोजनं किं किं करोति, अतिभोजनेन किं भवति, अनारोग्यं जनयति। सदा निरन्तरं किमपि खादन्तः भवामः। अतिभोजनम् इत्युक्ते एककाले अधिकभोजनमपि भवितुमर्हति, पुनः पुनः खादनमपि भवितुमर्हति। तत्र किम् इति न निर्दिष्टम्, अधिकं खादनम् इत्यर्थः। अतिभोजनम् अनारोग्यं जनयति, आयुषः क्षीणत्वं प्रापयति। यदा सम्यक् समये यावत् आवश्यकं तावदेव भुज्यते चेत्, योगादिकं क्रियते चेत् आयुषः वृद्धिः भवति, अन्यथा आयुः क्षीणं भवति, न्यूनं भवति इत्यर्थः। प्रापयति, स्वर्गप्राप्तिकारकं न भवति। अत एव तत्र श्लोके अस्वर्ग्यं, स्वर्ग्यं न, स्वर्गप्राप्तिकारकं न, तन्नाम नरकमेव, पापजनकं च। अस्वर्ग्यम् अतिभोजन, अपुण्यम् इत्युक्ते पापजनकं, पापं जनयति। एतत् सर्वमपि लोकविद्विष्टं, लोकाः इत्युक्ते जनाः न इच्छन्ति। लोकविद्विष्टम् इत्युक्ते द्विषन्ति इत्युक्ते किं, द्वेषं कुर्वन्ति इत्युक्ते न इच्छन्ति इत्यर्थः। अतिभोजनम् इच्छेयुः, जनाः अधिकं खादितुम् इच्छेयुः, किन्तु अनारोग्यम्, अनायुष्यं, नरकं, पापम् एतत् सर्वं कः इच्छति? कोऽपि न इच्छति। अतः जनाः द्विषन्ति। लोकविद्विष्टम् इति तदर्थम् उक्तमस्ति। तस्मात् तत् अतिभोजनं त्यक्तव्यं। तस्मात् तत् त्यक्तव्यम् इत्युक्ते अतिभोजनं त्यक्तव्यम् इति अर्थः। पुनः वदामि एकवारम्। अतिभोजनम् अनारोग्यं जनयति, अनायुष्यम्, आयुष्यं क्षीणं भवति, स्वर्गप्राप्तिः न भवति, पापजनकं च। लोकाः तत् द्विषन्ति जनाः। तस्मात् अतः तत् नाम अतिभोजनं परिवर्जयेत्, त्यक्तव्यं, त्यजेत्। त्यक्तव्यम् इति कर्मणि प्रयोगः भवति, त्यजेत् इति कर्तरि, परिवर्जयेत्, त्यजेत् इति अर्थः। विधिलिङ्गकारः, प्रथमपुरुष एकवचन। अग्रिम श्लोकं प्रति गच्छामः। अनित्यानि शरीराणि विभवो नैव शाश्वतः, नित्यं सन्निहितो मृत्युः कर्तव्यो धर्मसङ्ग्रहः। ह्यः अपि एकः श्लोकः आगतः आसीत्। गृहीतः इव केशेषु मृत्युना धर्ममाचरेत् इति आसीत्। धर्म कार्यं करणीयं, पुण्यकार्यं करणीयं, तत् किञ्चित् एतदपि तदिव तत्सदृशम् अस्ति। अनित्यानि शरीराणि विभवः नैव, न एव, नैव शाश्वतः, नित्यं सन्निहितः मृत्युः कर्तव्यः धर्मसङ्ग्रहः। अनित्यानि शरीराणि विभवः न एव शाश्वतः, नित्यं सन्निहितः मृत्युः कर्तव्यः धर्मसङ्ग्रहः। तत्र ह्यस्तनश्लोके विद्यामर्थं च साधयेत् इति कश्चन विषयः युक्तः आसीत्, किन्तु अवशिष्टः विषयः अस्मिन्नपि श्लोके समानः एव अस्ति। अन्वयः। शरीराणि अनित्यानि, अस्माकं शरीरं, देहः, एतत् अनित्यम्। अनित्यम् इत्युक्ते नित्यं न, शाश्वतं न इति तात्पर्यं। शरीराणि अनित्यानि। कति वर्षाणि? 60 वर्षाणि, 80 वर्षाणि, 100 वर्षाणि वा कदाचित् जीवामः वयम्। अतः एतद् अनन्तरं मरणं भवति। अतः एतत् शरीरम् अनित्यं। शरीराणि इति बहुवचनं। शरीराणि अनित्यानि। विभवः शाश्वतः न एव। विभवः इत्युक्ते ऐश्वर्यम्। ऐश्वर्यम् इत्युक्ते यत्किमपि भवितुमर्हति, तत्र भूमिः, धनम्, आभरणं, यत्किमपि भवितुमर्हति, ऐश्वर्यम्। एतत् शाश्वतं न एव। शरीरमपि अनित्यम्, एतदपि शाश्वतं न, परं नित्यं सन्निहितः मृत्युः, मरणम् अथवा यमः नित्यं सन्निहितः। नित्यं सन्निहितः इत्युक्ते प्रतिदिनम् अस्माकं समीपम् आगत्य तिष्ठति इति वा?
इति वक्तुं न शक्नुमः। तन्नाम तात्पर्यं किं? मृत्युः यदा कदापि आगन्तुम् अर्हति। वयं न जानीमः मृत्युः कदा आगच्छति इति। चिन्तयामः बहूनि वर्षाणि वयं जीवामः इति आशया बहुविध कुर्मः, श्वः एतत् कुर्मः, परश्वः एतत् कुर्मः इति। किन्तु मृत्युः कदा आगच्छेत्? वयं मार्गे गच्छन्तः भवामः, आक्सिडेण्ट् भवति वा, कदा किं भवति इति वयं न जानीमः। कदाचित् अस्वास्थ्यम् अनारोग्यं भवति वा। एवं मृत्युः नित्यं सन्निहितः। सन्निहितः इत्युक्ते समीपे स्थितः, समीपम् आगतः इति अर्थः। मृत्युः नित्यं सन्निहितः अस्ति इव। अतः अतः इति अत्र नास्ति, अत्र अस्ति। पश्यतु, मृत्युः नित्यं सन्निहितः अस्ति। अतः तस्मात् धर्मसङ्ग्रहः कर्तव्यः। तत्रापि आसीत् धर्ममाचरेत् इति आसीत् ह्यस्तनश्लोके। धर्मसङ्ग्रहः पुण्यकार्याणां सङ्ग्रहः। सङ्ग्रहः इत्युक्ते सञ्चयः, अधिकम् अधिकं करणीयं, योजनीयं। किं कर्तव्यम् अस्माभिः? धर्मसङ्ग्रहः कर्तव्यः। धर्मसङ्ग्रहं कुर्मः चेत्, पुण्यकार्याणि अधिकं कुर्मः चेत् स्वर्गे लोके अस्माकम् उत्तमं भवति, तत्र क्लेशः न भवति। यदि अधिकं पापं कुर्मः नरकं गच्छेम इति एका प्रतीतिः, अस्माकं तत्र विश्वासः। अतः धर्मसङ्ग्रहः कर्तव्यः। मृत्युः नित्यं सन्निहितः। नित्यम् इत्युक्ते प्रतिक्षणं प्रतिदिनम् इति अर्थः। सन्निहितः, समीपे तिष्ठति। अतः धर्मसङ्ग्रहः कर्तव्यः। यावत् शक्यम् अधिकं पुण्यकार्याणि सम्पादनीयानि। अनित्यानि शरीराणि, शरीरम् अनित्यमस्ति, कति वर्षाणि जीवामः, तदभ्यन्तरे बहूनि उत्तमानि कार्याणि कर्तव्यानि इत्यर्थः। विभवः अपि न शाश्वतः, ऐश्वर्यमपि न शाश्वतं। बहवः वयं किं कुर्मः? ऐश्वर्यं धनकनकादिकं सङ्गृह्य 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 स्थापयामः। तस्य सङ्ग्रहे अस्माकं मतिः भवति, बुद्धिः भवति। किन्तु अत्र वदति धर्मसङ्ग्रहः कर्तव्यः इति अत्र तात्पर्यं। भावार्थं पश्यामः। शरीराणि न नित्यानि। अनित्यानि इत्युक्ते न नित्यानि, अशाश्वतं, शाश्वतं न, तन्नाम अशाश्वतानि। ऐश्वर्यम् अपि न स्थिरं, न शाश्वतं। मृत्युः नित्यं समीपे एव तिष्ठति इव। तिष्ठति इव इत्युक्ते तिष्ठति एव इति वक्तुं न शक्यते। यदा कदापि आगन्तुम् अर्हति इति तात्पर्यम्। यदा कदापि मृत्युः सम्भवेत्, भवितुम् अर्हति। तस्मात् अतः पुण्यकार्याणि कर्तव्यानि। धर्मसङ्ग्रहः, वयं धनसङ्ग्रहं कुर्मः, तदपेक्षया धर्मसङ्ग्रहः कृतः चेत् उत्तमम् इति अत्र भावार्थः उच्यते। शरीराणि न नित्यानि, तन्नाम अशाश्वतानि। ऐश्वर्यमपि न स्थिरं। मृत्युः नित्यं समीपे एव तिष्ठति इव। यदा कदापि मरणं सम्भवेत्, यदा यस्मिन् कस्मिन् क्षणेपि यमः आगत्य उपस्थितः भवितुम् अर्हति। अतः पुण्यकार्याणि कर्तव्यानि। कर्तव्यः धर्मसङ्ग्रहः। केन इति प्रश्नः अत्र। मृत्युः सन्निहितः, अत्र मृत्युः इति कर्तृपदं। धर्मसङ्ग्रहः कर्तव्यः केन? अस्माभिः अथवा जनैः इत्यर्थः। तदा धर्मसङ्ग्रहः कर्तव्यः इति कर्मणि प्रयोगः भवति। अत्र कर्तृपदं न उक्तं। यः उत्तम सद्गतिम् इच्छति तेन धर्मसङ्ग्रहः कर्तव्यः इति अत्र अस्माभिः इति वक्तुं शक्यते, तेन इति वक्तुं शक्यते, जनेन इति वक्तुं शक्यते। आहत्य अत्र कर्मणि प्रयोगः। धर्मसङ्ग्रहः कर्तव्यः। कर्तव्यः इत्युक्ते करणीयः इत्यर्थः। कर्तव्यं, कर्तव्यम् इत्युक्ते अस्माकं मातृभाषायां सामान्यतः एतत् मम कर्तव्यं, मम ड्यूटी, ड्यूटी इति उच्यते। तत्रापि कर्तव्यं। कर्तव्यम् इत्युक्ते कर्तुं योग्यम्। अतः धर्मसङ्ग्रहः कर्तव्यः इत्युक्ते अत्र तव्यत् प्रत्ययः, तत्र अनियर् प्रत्ययः। करणीयः इत्यत्र अनियर् प्रत्ययः, एषः व्याकरणांशः भवति। अतः
सर्वेषां धातूनामपि क्रियापदे सर्वेषां धातूनामपि तव्यत् प्रत्ययः अपि भवति, अनीयर् प्रत्ययः अपि भवति। भवन्तः जानन्ति वा न वा, कदाचित् केचन जानीयुः। तदा अनीयर् चेत् करणीयः इति वक्तव्यम्। तदेव पुल्लिङ्गे चेत् करणीयः, स्त्रीलिङ्गे करणीया, नपुंसकलिङ्गे करणीयम् इति भवति। धर्मसङ्ग्रहः इति पुल्लिङ्गत्वात् अत्र कर्तव्यः इति भावः। अनित्यानि शरीराणि विभवो नैव शाश्वतः, नित्यं सन्निहितो मृत्युः कर्तव्यो धर्मसङ्ग्रहः। अग्रिम श्लोकं प्रति गच्छामः वयम्। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं, सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। अस्माकं नेत्रद्वयमस्ति। अत्र वदति अस्मिन् श्लोके, यस्य शास्त्रज्ञानं नास्ति सः वस्तुतः अन्धः इति उच्यते। क्षम्यताम्। अनेक संशयोच्छेदी प्रथमं पदविभागं पश्यामः। अत्र पदविभागे भवतां ज्ञानाय एवं लिखितम् अनेक संशय उच्छेदी इति एकमेव पदं तद्। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं, परोक्ष अर्थस्य, प्रत्यक्ष परोक्ष इति अर्थस्य दर्शनं, सर्वस्य लोचनं शास्त्रं यस्य नास्ति अन्धः, अन्धः इत्यत्र नास्ति अन्धः नास्त्यन्धः इति यण् सन्धिः, नास्ति अन्ध एव सः। अत्यन्तं प्राथमिक अंशाः इत्यतः तादृशसन्धिज्ञानं सर्वमत्र अस्माभिः न दत्तं, जानन्ति सर्वे इत्यतः। नास्ति अन्धः एव सः पदविभागे अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं, सर्वस्य लोचनं शास्त्रं यस्य न अस्ति, न अस्ति नास्ति सवर्णदीर्घः, नास्ति अन्धः नास्त्यन्धः यण् एव सः। अन्वयः अनेक संशयोच्छेदी किं तद् शास्त्रम् इत्युच्यते। शास्त्रं नाम व्याकरणशास्त्रं, धर्मशास्त्रं, मीमांसाशास्त्रम् एवं वेदान्तशास्त्रं, बहूनि शास्त्राणि विद्यन्ते, बहूनि शास्त्राणि सन्ति। शास्त्राणि किं कुर्वन्ति? अस्माकं संशयानां निवारणं कुर्वन्ति, संशयान् परिहरन्ति। अस्माकं कश्चन सन्देहः भवति, एवं कथं व्यवहरणीयं, ग्रन्थे किम् उक्तम् इति, एवं संशयानां सन्देहानां परिहारकाः, परिहारकाणि शास्त्राणि अथवा निवारकाः ग्रन्थाः। ग्रन्थः पुल्लिङ्गः, शास्त्रं नपुंसकलिङ्गं भवति। अनेक संशय उच्छेदी, उच्छेदी इत्युक्ते निवारकम् अत्र अस्ति, छेदी निवारकः, निवारयति, संशयान् परिहरति, डौट् क्लियर् करोति। किं तत्तु शास्त्रम्। अनेक संशयोच्छेदी, उच्छेदी इत्युक्ते निवारकम्, नपुंसकलिङ्गम् अस्ति तद्। यतः शास्त्रं, शास्त्रम् इति नपुंसकलिङ्गम्, अतः एव अनेक संशयोच्छेदी, उच्छेदी इति नपुंसकलिङ्गपदं, यतः शास्त्रस्य विशेषणं, तदर्थम् एतदपि नपुंसकलिङ्गम्। यदि पुल्लिङ्गं स्यात्, उच्छेदी इति दीर्घः स्यात्, तादृश सन्दर्भः आगच्छति चेदेव वयं द्रष्टुं शक्नुमः। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं शास्त्रं। प्रत्यक्षं यद् वयं न जानीमः, वाच्यार्थे न लभ्यते, परोक्षः कश्चन अर्थः भवति, तत्सर्वं कः अस्मान् बोधयति इत्युक्ते शास्त्राणि अस्मान् बोधयन्ति। शास्त्रपठनात् तस्य अवगमनं भवति इत्यर्थः। अतः तादृशं सर्वस्य लोचनं, सर्वस्य इत्युक्ते सर्वेषां विचाराणाम् इत्यपि वक्तुं शक्यते, अथवा सर्वस्य जनस्य इत्यपि वयम् अर्थं वक्तुं शक्नुमः। इदमित्थम् इति वक्तुम् अत्र किमपि नास्ति अस्मिन् श्लोके। यः वदति तस्य विवक्षा, विवक्षा इत्युक्ते वक्तुम् इच्छा, यः कथयिता अस्ति, यः वक्ता अस्ति, तस्य भावः कः,
विवक्षा नाम तद् सर्वक्रियापदानामपि भवति। वक्तुम् इच्छा विवक्षा, गन्तुम् इच्छा जिगमिषयो। यः वदति तस्य भावः सर्वस्य इत्युक्ते सर्वस्य जनस्य इत्यपि भवति, सर्वस्य विषयस्य इत्यपि भवितुमर्हति। अस्य लोचनं, लोचनम् इत्युक्ते नेत्रं, तद् शास्त्रं वर्तते, शास्त्रमस्ति। यस्य तत् नास्ति, यस्य जनस्य तत् नास्ति, तत् नास्ति इत्युक्ते परोक्षार्थस्य दर्शनं शास्त्रं यद् नास्ति तन्नाम येन शास्त्रं न अधीतं, यः शास्त्रं न अधीतवान्, न अभ्यस्तवान्, न पठितवान् इत्यर्थः। पठितवान् इति सामान्यप्रयोगः, सामान्यतः पठनम् इति। अध्ययनम् इत्युक्ते किञ्चित् विशेषार्थः तत्र बुध्यते। अतः येन शास्त्रं न अधीतं, येन शास्त्रं न पठितं, येन शास्त्रं न अभ्यस्तं, सः अन्धः एव भवति। यद्यपि तस्य नेत्रद्वयं वर्तते तथापि यस्य शास्त्राध्ययनं नास्ति सः अन्धः एव। नेत्रे सत्यपि, नेत्रं नाम नेत्रद्वयं, नेत्रे नेत्रं, नेत्रे नेत्राणि, सः वस्तुतः अन्धः। तन्नाम यः द्रष्टुं न शक्नोति सः अन्धः भवति। अतः यस्य शास्त्रज्ञानं नास्ति वस्तुतः सः अन्धः इति अस्य श्लोकस्य तात्पर्यं। भावार्थं वयं पश्यामः। अत्र अस्ति इति एव क्रियापदमस्ति, अन्धः एव भवति इति वक्तुं शक्यते। अद्याहारः वर्तते, अस्ति, अस्ति इति पदप्रयोगः श्लोके अस्ति, तत्र वर्तते भवति इति वयं ब्राकेट् मध्ये स्थापितवन्तः। सर्वस्य लोचनम् अस्ति इति तात्पर्यं। यस्य तद् नास्ति, शास्त्राध्ययनं नास्ति, शास्त्रज्ञानं नास्ति, सः अन्धः एव भवति इति अस्य अर्थः। बहूनां संशयानां निवारकं किं तत् शास्त्रम्। अज्ञातविषयाणाम् अवगमनकारकम्, अवगमनं नाम ज्ञानम् इत्यर्थः। अवगच्छति, जानाति इति पर्यायपदम्। अवगच्छति, जानाति। अज्ञातविषयाणां, ये विषयाः अस्माभिः न ज्ञाताः ते अज्ञातविषयाः इत्युच्यते। अज्ञातविषयाणाम् अवगमनकारकं, वयं सर्वान् विषयान् न जानीमः, अस्माकं पितरौ वा अथवा बाल्ये सर्वं बोधितं न भवति, परन्तु तत्सर्वमपि वयं शास्त्राध्ययनेन ज्ञातुं शक्नुमः। शास्त्रं तत्सर्वम् अस्मान् अवगमयति, ज्ञापयति, बोधयति इत्यर्थः। अवगमनकारकम्, अवगमनं करोति तत् शास्त्रं। सर्वस्य नेत्रं शास्त्रं, सर्वस्य नेत्रं, नेत्रं नाम यद् द्रष्टुं योग्यमिति, तद् वस्तुतः शास्त्रम्। अतः येन न अधीतं, सर्वस्य नेत्रं शास्त्रं यदस्ति तद् येन न अधीतं, येन न अभ्यस्तं, सः अन्धः एव। सः अन्धः इव किमपि द्रष्टुम्, अत्र द्रष्टुम् इत्युक्ते अवगन्तुम् इत्यर्थः। अवगन्तुम् इत्युक्ते ज्ञातुं, ज्ञातुं न शक्नोति, न प्रभवति इत्यर्थः। यस्य शास्त्रज्ञानं नास्ति सः किमपि अवगन्तुं, किमपि ज्ञातुं न शक्नोति इत्यर्थः। किमपि ज्ञातुं न शक्नोति इत्यतः एव सः अन्धः। यदि किमपि द्रष्टुं न शक्नोति सः वस्तुतः अन्धः भवति। अत्र शास्त्राध्ययनं नास्ति, अतः किमपि ज्ञातुं सः न शक्नोति, अवगन्तुं वा न ज्ञातुं न शक्नोति, तस्मात् सः अन्धः। नेत्रे सत्यपि सः अन्धः इति अत्र भावार्थः। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं, परोक्षार्थस्य दर्शनं, सर्वस्य लोचनं शास्त्रं, यस्य नास्त्यन्ध एव सः। तत्र उच्छेदी इति नपुंसकलिङ्गम् इति मया उक्तं। परोक्षार्थस्य इति, परोक्षार्थः, परोक्षः अर्थः, स परोक्षार्थः, तस्य षष्ठी नाम पुल्लिङ्ग, षष्ठी एकवचनं, दर्शनं नपुंसकलिङ्गं, सर्वस्य षष्ठी विभक्तिः, लोचनं शास्त्रं सर्वं नपुंसकलिङ्गं, यस्य, यस्य तदपि षष्ठी, नास्ति लट्लकारः वर्तमानकालः,
अन्धः पुल्लिङ्गः प्रथम एकवचनं, सः अपि पुल्लिङ्गः, एव इति अव्ययम्। अत्यन्तं सरलपदानि एव अत्र वर्तन्ते, तदर्थम् अत्र कठिनपदार्थेऽपि विशिष्य बहूनि पदानि अत्र न दत्तानि। एतत् सर्वं वयं जानीमः इति मत्वा संशयाः सन्ति चेत् अग्रे प्रष्टुं शक्नुवन्ति। अग्रिम श्लोकं प्रति गच्छामः। अन्नदाता भयत्राता विद्यादाता तथैव च जनिता चोपनेता च पञ्चैते पितरः स्मृताः। अन्नदाता, भयत्राता, विद्यादाता, तथा एव च जनिता च उपनेता चोपनेता। तत्र एवमेव पदविभागः कर्तव्यः। चोपनेता इति न करणीयम्। च उपनेता गुणसन्धिः। च उपनेता च पञ्च एते पञ्चैते वृद्धिसन्धिः। पितरः स्मृताः। अन्नदाता, भयत्राता, विद्यादाता, तथा एव च जनिता च उपनेता च पञ्च एते पितरः स्मृताः इति अत्र पदविभागे दर्शितम्। अन्नदाता, भयत्राता, विद्या, अत्रापि एतत् सर्वम् एकं पदं। विद्यादाता, भयत्राता, अन्नदाता, एवं स्पष्टप्रतिपत्तये अत्र एवं कश्चन रेखा हाइफन् कृतमस्ति। नो चेत् भयत्राता इति न पठनीयम् इति धिया। अन्नदाता, भयत्राता, विद्यादाता, तथा एव च जनिता च उपनेता च पञ्च एते पितरः स्मृताः। दाता इत्युक्ते दानकर्ता, दातृशब्दः। यथा माता, पिता इति भवति, भ्राता, ऋकारान्तः पुल्लिङ्गः दातृशब्दः। यथा भ्रातृशब्दः, मातृशब्दः, पितृशब्दः, तद्वत् ननान्द्रो, दुहित्रो एवं ऋकारान्त शब्दाः सन्ति। तद् ऋकारान्त पुल्लिङ्गः दाता इति, दानकर्ता। त्राता, अत्रापि रक्षकः। यः त्रायते सः रक्षति, सः रक्षकः। जनिता, जनयिता इति अर्थः। जनयिता जनकः, तन्नाम पिता इति। उपनेता, यस्य उपनयन संस्कारं कारयति सः उपनयन संस्कारकर्ता इति अस्ति, सः उपनेता। एवम् अत्र दाता, त्राता, जनिता, उपनेता इत्येतेषाम् अर्थाः अत्र दत्ताः। अन्वयः। अन्नदाता, भयत्राता, विद्यादाता, जनिता, तथा एव उपनेता च एते पञ्चपितरः स्मृताः। अत्र पञ्चपितरः सन्ति। वयं तु अस्माकं पिता इत्युक्ते यः जन्म दत्तवान् सः पिता इति वयं पितृभावेन सः एव पिता इति वयं मन्यामहे, वयं चिन्तयामः। अत्र पञ्चपितरः स्मृताः इत्युक्ते उक्ताः, ग्रन्थे उक्ताः इत्यर्थः। अन्नदाता, यः अन्नं ददाति सोऽपि पिता। यः भयात् त्रायते, भयात् रक्षति अस्मान्, सोऽपि पिता। यः विद्यां ददाति सोऽपि पिता। यः वस्तुतः अस्माकं जन्म दत्तवान्, जनयिता, सः पिता। तथा च उपनेता, उपनयन संस्कारं कारयति सः। एते पञ्चपितरः, एते पञ्च अपि पितृपदेन अत्र कथनं भवति। पितरः स्मृताः इत्युक्ते उक्ताः, ग्रन्थेषु एतेषां पितृत्वम् उक्तम्। अन्नदाता, भयत्राता, भयात् त्रायते, भयात् रक्षति इति। विद्यादाता, यः विद्यादानं कृतवान् सः, यः जनकः जन्म दत्तवान्, यः उपनयनं च कारितवान्, एते पञ्च पितरः इति उच्यन्ते। पञ्चपितरः स्मृताः। ऋकारान्तपुल्लिङ्गः इत्युक्तं। च इति अव्ययम्, एव इति अव्ययम्, पञ्च इति तु संख्यावाचकम्।
पितरः स्मृताः। पिता पितरौ पितरः प्रथमान्तं प्रथमा बहुवचनं। भावार्थः यः अन्नं ददाति भयात् रक्षति विद्यां ददाति जनयिता जनकः उपनयन उपनयन संस्कार अत्र कश्चन दोषः अस्ति टङ्कणे टैपिङ्ग् मध्ये दोषः जातः उपनयन संस्कारम् इति भवेत् अत्र उपनयन संस्कारं वयम् अनन्तरम् अहम् अत्र परिष्कारं करिष्यामि उपनयन संस्कारं च निर्वर्तयति इत्येते पञ्चपितरः इति कथ्यन्ते स्मृताः इत्युक्ते इति वदामः। एवम् अन्नदाता भयत्राता विद्यादाता तथैव च जनिता चोपनेता च पञ्चेते पितरः स्मृताः। एवं उपनयन संस्कार इति अस्ति अत्र कश्चन दोषः वर्तते एतदहम् अनन्तरं सम्यक् करिष्यामि। एते पञ्च पितरः स्मृताः। अद्य वयं चतुरः श्लोकान् पठितवन्तः। ह्यः अपि चत्वारः श्लोकाः पठिताः। चतुरः श्लोकान् इति किमर्थं वदामि इत्युक्ते श्लोकान् इति द्वितीया बहुवचनं संख्यायां चतुरः इति वक्तव्यं भवति। अतः चतुरः श्लोकान् पठितवन्तः। आहत्य अष्ट श्लोकाः अभवन्। इदानीम् अद्य वयं ह्यः कश्चन समयः न्यूनः आसीत्। अद्य वयं सन्देहान् प्रष्टुं शक्नुमः। अद्य समयः वर्तते। यः कोऽपि अनुज्ञायते मया सन्देहः अस्ति चेत् कृपया पृच्छन्तु। अद्य अधिकसमयः वर्तते। अग्रिमश्लोकं वयं श्वः पश्यामः। इदानीं येषां संशयाः सन्ति कृपया पृच्छन्तु। अत्यन्तं सरलमस्ति। अहं चिन्तयामि संशयाः एव न सन्ति कस्यापि इति। How many subhashitas do we have for the syllabus, Bagni? एतस्मिन् नीतिचन्द्रिकायां 14 अधिक 100 114। अस्तु भगिनि, धन्यवादः। आचार्य नमस्ते। नमस्ते। एते श्लोकाः पुस्तकरूपे सन्ति किम् इति मम प्रश्नः अस्ति महोदय। तद् ते इदानीं स्लैड्स् वस्तुतः मया एकं पुस्तकं प्राप्तम्। अहं कथञ्चित् कष्टेन महता परिश्रमेण चित्तूरु तः आनायितवती। एकं हार्ड् कापी आवश्यकम् इति। यत् वयं सर्वे हार्ड् कापी जनाः एव मम समीपे भवतु इति अहम् आनायितवती। परन्तु तद् योमा मध्ये तेषां समीपे वर्ड मध्ये प्रायशः अस्ति 5 एव। एतत्तु ते परीक्षार्थं चित्तूरु सभा आन्ध्रे। कृपया कोर्स पेज मध्ये अपलोड करोतु भगिनि। नैव तद् योमा मध्ये यद् स्लैड्स् कुर्वन्ति तत्र भवतां सर्वं प्राप्यते खलु। स्लैड्स् एव प्रिंट स्वीकर्तुं शक्यते किल। तदा अत्र किमस्ति अहं दर्शयामि। अत्र पश्यन्तु, मां पश्यन्ति खलु। केवलम् एवं श्लोकः अस्ति अत्र। अत्र किमपि कठिनपदार्थः वा अन्वयः किमपि नास्ति। एतत् मया कृतम्। अत्र अन्वयः पदविभागः कठिनपदार्थः। अतः एतत् स्वीकृत्य अपि बहु प्रयोजनं नास्ति भवताम्। अस्तु। अपि च महोदय अद्यतनकक्षायाः एकः प्रश्नः अस्ति मम। अत्र उपनेता इति पद्यविषये इति पदविषये उपनेता इत्युक्ते यः अस्मान् ब्रह्मणः समीपे नयति इति उपनेता इत्यपि वक्तुं शक्यते खलु। आमाम् आम्। तत्र इत्युक्ते नयति इति नेतृशब्दः ऋकारान्तः नेता इति।
तत्र आमां तथैव वस्तुतः इदानीं गायत्री मन्त्रोपदेशः भवति तत्र तथैव अस्माभिः अर्थः वक्तव्यः अतः सः तु अस्माकं एतदेव आम् अवगतं धन्यवादः धन्यवादः अन्यः अस्ति वा नमस्ते भगिनी नमस्ते भगिनी नाम किं भगिनी मम नाम वा हा मम नाम मानसा अहं व्योमतः अस्मि अहम् अत्र अन्म्यूट् करोमि अद्य मानस वा आमां भवती ह्यः आसीत् अहमपि ह्यः आसं भगिनी अस्तु वदतु किं करणीयम् अहम् अन्येषां जनानाम् अन्म्यूट् करिष्यामि इदानीं प्रश्नानि अत्र प्रश्नाः Q&A मध्ये अपि सन्ति भगिनी एवं वा अस्तु अहं प्रथमं तु अन्म्यूट् करोमि समयः अनन्तरम् अस्ति चेत् तत्र पश्यामि समयः इतोपि 10 निमेषः कला भगिनी कृपया पृच्छतु जयराम महोदयः इतोपि लैन् जयराम मध्ये अपि च एकः अपि अस्ति मम प्रश्नः यदि स्वयंसेवकः भवितुम् अहम् इच्छामि तर्हि किं करणीयम् तदेव इदानीं सा नागश्री भगिनी उक्तवती किल महोदय तत्र क्लास् मध्ये इदानीम् अत्र मम किञ्चित् क्लेशः भवति अत्र हस्तम् उत्तोलयन्ति मम प्रश्नः अस्ति सन्देहः अस्ति इति तस्य जनस्य तदा अन्म्यूट् करणं इति एकं कार्यं क्लास् मध्ये इति एकं कार्यम् तदर्थमेव सा पृष्टवती इत्युक्ते योमजनाः एव कर्तुं न शक्नुवन्ति इत्यतः ते पृष्टवन्तः तर्हि तु साहाय्यं कर्तुं शक्यते मम शक्यते वा ಅದು ಮಾನಸ ಅವ್ರಿಗೆ ಹೇಳ್ಬಿಡಿ ನಾಗಶ್ರೀಗೆ ಜಯರಾಮ್ ಅವರು ಹೆಲ್ಪ್ ಮಾಡ್ತಾರೆ अस्तु महोदय वयं सम्पर्कं कुर्मः भवतः नाम अत्र लिखितवती जयरामः जयराम महोदय कन्नडं जानाति वा ಹೌದು ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ अस्तु ಮೂಲತಃ भवान् तमिळु वा तमिळ् मलयाळं सर्वं जानामि मातृभाषा इति काचित् भवति खलु कदाचित् पितृभाषा अपि भवति मम मातृभाषा तु मातृभाषा द्वयम् अस्ति मम मलयाळं च तमिळ् च अस्तु महोदय धन्यवादः नमस्ते जी कला கலா எஸ் கலா இல்ல அந்த இந்த சுபாஷிதத்துக்கெல்லாம் நீதி சந்திரிகா इंग्लिश मीनिंग போடுவே भवती कया भाषया वदति तमिळु भाषया वदति वा अहं न जानामि भगिनि एतत् संस्कृतमाध्यमेन एव अस्ति अरे इंग्लिश मीनिंग वुड यू प्लीज पुट इंग्लिश मीनिंग न इत्युक्ते एतद् संस्कृतज्ञानार्थमेव अस्ति वस्तुतः अत्यन्तं सरलभाषया भवति इतः पूर्वम् अस्तु केन् यू अण्डर्स्टाण्ड् भवति अर्थः भवति वा अहं यद् वदामि अवगमनं भवति वा किल वर्ड्स गुड नॉट अंडरस्टैंड सो ओनली अतः तर्हि भवत्याः इत्युक्ते इदानीं किं भवति अस्मिन् एतस्यां कक्षायां भवत्याः स्तरजनाः न स्युः किञ्चित् अड्वान्स्ड् भवन्ति अतः तावत् इंग्लिश मीनिंग वयम् अत्र दद्मः चेत् किञ्चिदपि प्रयोजनं नास्ति संस्कृत अध्ययनस्य மீன் ஒரு இந்த 2 லைன்ஸ் யாவது நீங்க வந்து கொண்டு போட்டா கொஞ்சம் பதப்பதார்த்தத்துக்கு வேண்டாம் பட் 2 லைन्स कंटिन्यू तदर्थम् अन्यत् किमपि एकं फस्ट् बिगिनर्स् कोर्स् भवति प्लीस् अटेण्ड् बिगिनर्स् कोर्स् एतत् किञ्चित् कष्टं भवति वयम् अत्र इंग्लिश अर्थं न दद्मः तदा आङ्ग्लपाठः एव भवति न तु संस्कृतस्य पाठः एतत् अहं स्पष्टं वदामि अस्माकम् उद्देश्यं संस्कृतस्य किञ्चित् प्रचारः करणीयः इति इदानीं विषयज्ञानमपि आवश्यकं संस्कृतभाषाज्ञानमपि आवश्यकम् अहम् अतः एव अत्यन्त सरलभाषया वदामि गृहे एव वदामः यदि समग्रश्लोकस्य इंग्लिश मीनिंग दद्मः वयं दातुं शक्नुमः न इति न असामर्थ्यस्य प्रश्नः न
परन्तु तदा इंग्लिश एव पठितं भवति, न तु संस्कृतं। देशे सा एव स्थितिः अस्ति। किं वदन्ति अन्ये एतद् विषये? संस्कृते विषये मम किञ्चित् नैर्भर्यम् अस्ति। राधा भगिनी हा, कृपया अनम्यूट करोतु। आं भगिनी, हरि ओम्। नमस्ते भगिनी। नमस्ते भगिनी, सम्यक् अवगतं भगिनी, बहु धन्यवादाः। हा, वदतु, कोऽपि सुलभमेव। प्रश्नः अस्ति वा? संशयः सुलभम् अस्ति वा? सुलभमस्ति भगिनी, हा, सम्यक् अत्र अवगतम्। इदानीं सर्वे शृण्वन्तः सन्ति। सुलभम् इति अपेक्षया वयं सरलम् इति पदप्रयोगं कुर्मः। तद् अस्तु। स्टाण्डर्ड्, शुद्धं। सुलभम् इति न अशुद्धं, किन्तु संस्कृते सुष्ठु लभ्यते इति सुलभम्, दुर्लभं सुलभम् इति। तद् अस्माकं कर्णाटके कन्नडभाषायाः प्रभावः भवति सुलभम् इति। तदपेक्षया सिम्पल् इति यत् कथ्यते, सरलम् इति वदामः चेत् सुन्दरं। तद् एक उत्कृष्टप्रयोगः भवति, सर्वेषाम् अवगमनम् अभवत्। वयम् इतोपि पठन्तः स्मः खलु, अतः सरलम् इति वदन्तु, सम्यक्। सुलभम् इति न दोषः। डिक्शनरी मध्ये सुलभम् इत्यस्य सिम्पल् इति अर्थः लभ्यते, तथापि सरलम् इति प्रयोगः प्रशस्तः, उत्तमोत्तमः इति। धन्यवादः भगिनी। अस्तु, अग्रे। भगिनी, अहं न द्रष्टुं शक्नोमि कः हस्तम् उन्नयति, कः न हस्तम् उन्नयति। अहं जानामि किल भगिनी, एतद् तत्र नागश्री भगिनी एव प्रष्टव्या। अहमपि So if you want to become a volunteer, we should know that no, I am not able to see. अद्य न, भवत्याः ईमेल ID दान अनन्तरमेव सा तदनुगुणं सेण्ड् करोति। अस्तु अस्तु अस्तु, धन्यवादः। विषये कोऽपि प्रश्नः अस्ति वा? अन्ये पृच्छन्तु कृपया। नमस्ते महोदय। यामिनी हयः वर्गस्य त्रयः श्लोकान् मम एक संशयः अस्ति। तृतीये श्लोके वा? तृतीये श्लोके अपवित्रं भोजनं कथम् अपवित्रं भवति? अपवित्रम् इत्युक्ते तत्र ಹಳೇದು ನೆನ್ನೆದು ಅಂತನ, ಯಾರಾದ್ರೂ ಎಂಜಿಲು ಮಾಡಿರೋದು ಅಂತನ, अपवित्रं किमपि भवितुम् अर्हति तत्र। अपवित्रम् इत्युक्ते तदेव, अहं न ऋषिः इदमित्थमिति वक्तुं न पवित्रं। पवित्रम् इत्युक्ते पूतम् इति, पूतं पवित्रं पावनम् इत्यादि समानार्थः। एकं तु पर्युषितं, यदा यातयामं पर्युषितम् इति आयुर्वेदे उच्यते, तदपि तत्सर्वं वयं खादामः एव। फ्रिड्ज् मध्ये वयं शीतके स्थापयित्वा हस्तनमपि अद्य खादामः, तदपि भवितुम् अर्हति। अथवा अन्यस्य उच्छिष्टं, भवती यद् उक्तवती, एतदपि भवितुम् अर्हति, एञ्जलु इति वदामः। एतद् अपवित्रं न, अथवा अन्यत् किमपि प्राणिनः स्पर्शः भवति, तादृशमपि भवितुम् अर्हति। अपवित्रम् इत्युक्ते एतावन्तः अर्थाः भवितुम् अर्हन्ति। अस्तु अस्तु, धन्यवादः महोदय। अग्रे अग्रे अन्येषाम् अवसरं कल्पयामः, ये केऽपि पृच्छन्तु कृपया। महोदय, विभवः इति पदस्य अर्थः तत्र ऐश्वर्यं, किन्तु विभवः इत्युक्ते धनसम्पन्नः इत्यपि अर्थः अस्ति खलु? विभवयुक्तः इति भवान् वदति। विभवः इत्युक्ते द्रष्टव्यं महोदय। विभवः इत्युक्ते कः प्रत्ययः तत्र अस्ति, मूलं किम् अस्ति, प्रत्ययः कः अस्ति, कस्मिन् अर्थे अस्ति, तत्र तु भूधातु एव अस्ति खलु? विशेषेण भवः इत्यपि अर्थः भवति, किन्तु एकस्य पदस्य बहवः अर्थाः भवन्ति महोदय। सत्यं सत्यं सत्यं। अतः सामान्यतः भवन्तः कोशं पश्यन्तु, डिक्शनरी मध्ये नम्बर् 1 2 3 4 एवं बहवः अर्थाः तत्र लिखिताः भवन्ति। आम्, यदा वयं भोजनं कुर्मः तदा विभवः इति यदि सर्वाणि पदानि तत्र सन्ति, तत्र वयं वदामः तत्र विभवः भोजनं, विभवं भोजनम् इत्येव वक्तुं शक्यते।
तत्र तद् भवतः मातृभाषा प्रभावः वा? मातृभाषा तु न न न अस्ति। न न न एतद् अहं किमर्थं वदामि, अत्र बहवः तमिळ् जनाः स्युः, अहम् इदानीम् अकस्मात् स्मृतवती, एतत् वस्तुतः वैभवम् इति, तत्र वैभवम्। तमिळ् जनाः वैभवम् इति एक फङ्क्षन् इत्यर्थे पदप्रयोगं कुर्वन्ति, सत्यं खलु? आमामामां सत्यं अद्य मया बेङ्गलूर् गन्तव्यमस्ति, श्वः तत्र एक वैभवम् अस्ति इति। एतत् एतद् वैभवम् इत्युक्ते वयं तु एतत् कथम् इत्युक्ते अहं मम PhD काले तमिळ् भाषा प्रभावः इति तदा अहम् एतत् पदं ज्ञातवती, एवं तमिळ् भाषाभाषिणः स्वभाषा प्रभावेण संस्कृते अपि एवं वदन्ति इति तदा मया ज्ञातम्, अतः पृष्टवती। पश्यामः महोदय, विभव इति अहं तत् द्रक्ष्यामि, तथापि अस्ति। अस्तु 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 धन्यवादः धन्यवादः। हा, अन्यः? नमो नमः महोदय। नमो नमः। अस्वर्ग्यं तत्र भरतः। भरतः, मम नाम भरतः। अस्वर्ग्यं हा। तत्र नेत् प्रत्ययः अस्ति वा? ल्यप् वा? नेत् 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 किमिति? अस्वर्ग्यं ण्यत् वा? हा ण्यत् भवितुमर्हति। भवता किम् अधीतं महोदय? किमित्युक्ते अहं वक्तुं न शक्नोमि। अहं किञ्चित् व्याकरणं जानामि। हा हा हा, ण्यत् प्रत्ययः वा इति द्रष्टव्यम्, अहमपि तद् न दृष्टवती, यतः तत्र स्वर्ग, तत्र कथं पदपदार्थ व्युत्पत्तिः इति तत्र द्रष्टव्यं। सामान्यतः यकारः भवति चेत् बहुत्र भवति, ल्यपि भवति, ण्यत् भवति, ण्यत् णित् इत्युक्ते एतत् सर्वं कदाचित् एषः विषयः अन्येषां कृते कदाचित् बहु प्रौढं भवितुम् अर्हति। णित् भवति चेत् पुनः अस्तु तत्र इदं अस्तु भवति, अस्तु अर् इति अहं भवति खलु, द्रक्ष्यामि। स्वर्ग्यम् अर् इति भवति। न, भवतः प्रश्नः साधु अस्ति, किन्तु ममापि जिज्ञासा वर्धते, अहं अहमपि दृष्टवती। द्रक्ष्यामि पश्यतु, निश्चयेन कोशे तस्य विवरणं भवति। अहं द्रक्ष्यामि। विभव अत्र भूधातु घय तथा अच् प्रत्यय किं भवितुमर्हति, घञ् प्रत्ययः भवितुम् अर्हति, प्रत्यय भवितुमर्हति किल? अर्हति। सन्निहितः तत्र सं नि इति उपसर्गे किं धातु अस्ति? सत् निष्ठा निहितः, प्रत्ययः अस्ति किल? सत् नि हित। सन्निहितः तत्र ट प्रत्ययः, किन्तु धातु किम् अस्ति? धातुः वा? हम्म। निहत निहित निहन्यते, द्रष्टव्यं महोदय, मयापि तद् दृष्ट्वा वदामि निश्चयेन। ममापि जिज्ञासा वर्धते एवं पृच्छन्ति चेत्। पश्यतु, इदानीं मम इतोपि प्रश्नः अस्ति वा भरत भवतः? one more question. उच्छेदि उच्छेदि तत्र छेद धातु अस्ति। छेदयति इत्युक्ते तत् वस्तुतः छेदनम् इत्युक्ते कर्तनम् इति, परन्तु यदा मम प्रश्नः अस्ति प्रत्ययः किम्? उच्छेदि तत्र इकारान्त प्रत्ययः किम्? न स्मरामि महोदय। छेदयति उच्छेदि इति इदानीं छेदिनी छेदीनि इति भवति, तद् शास्त्रमिति नपुंसकलिङ्गत्वात् तदेव। तत्र प्रत्ययादिकं सर्वं यतः कः प्रत्ययः इति मम बुद्धौ नास्ति, मयापि एतत् दृष्ट्वा वक्तव्यं। सामान्यतः एतावान् अर्थः पर्याप्तः भवति इत्यतः अहमपि दृष्टवती न भवामि। ओके, I'll check. आचार्य तत्र छिद् नमस्ते। नमस्ते महोदय। अन्यः कश्चन पृच्छति भगिनि? नमस्ते, Anne here. Lokavidvishtam panchamyam shloke means hatred, enmity for people. लोकविद्विष्टं, Yes. न हेटिंग नास्ति, द्वेषः इत्यस्य साक्षात् पदः द्वेषः, वैरम् इति, मात्सर्यम् इति न अर्थः। लोकाः इत्युक्ते जनाः एतत् न इच्छन्ति, द्विषन्ति। हेटिंग इत्युक्ते साक्षात् आङ्ग्लभाषायाः अर्थं न स्वीकरोतु, हेट् इति न अर्थः। जनाः न इच्छन्ति, किं न इच्छन्ति? अनारोग्यं न इच्छन्ति, अनायुष्यं न इच्छन्ति,
नरकं न इच्छन्ति, पापं न इच्छन्ति, न इच्छन्ति इत्युक्ते द्विषन्ति इत्यर्थः, तथा तात्पर्यम्। धन्यवादः। अस्तु अस्तु अत्र वयम् अद्यतन यदि अन्येषां सन्देहाः सन्ति वयं श्वः अपि पुनः वार्तालापं कुर्मः। अहं चिन्तयामि अत्र श्लोकानां विवरणापेक्षया कदाचित् प्रश्नाः एव अधिकाः भवितुम् अर्हन्ति, अथवा केषाञ्चन एव एवं सन्देहः सर्वे अपि न पृच्छन्ति अथवा सन्देहाः न स्युः अथवा प्रष्टुं न ज्ञायते वा अहं न अवगच्छामि। वयं श्वः मिलामः। अद्य वयं कक्षां भगिनी समापयामः। एकनिमिषं तत्र कापि भगिनी पृष्टवती कुत्र PDF सर्वं लभते इति। एकक्षणम् अहम् अत्र स्क्रीन् शेर् करोमि। अस्तु, अत्र स्टाप् शेर् करोमि वा अहम्? आं महोदय, भवती स्टाप् करोतु एकक्षणम्। एतदस्ति अस्माकं लर्निङ्ग् डैश्बोर्ड्। अत्र इदानीं नीतिचन्द्रिका इति नाम अस्ति। तत्र अन्ते गच्छामः चेत् अत्र भवति कण्टेण्ट्स्, ह्यस्तन वीडियो अस्ति, तदपि द्रष्टुं शक्नुवन्ति। अनन्तरम् आडियो ध्वनिमुद्रणमपि अस्ति। श्रोतुम् इच्छन्ति चेत् समयः न्यूनः अस्ति, अतः अहं केवलं श्रोतुम् इच्छामि चेत् आडियो अपि अस्ति। अनन्तरं स्लैड्स् अपि अस्ति। अत्र डौन्लोड् अपि कर्तुं शक्यते। ह्यस्तन स्लैड् अस्ति। गतकक्षायाः स्लैड् अनन्तरदिने अप्लोड् क्रियते इति चिन्तयामि। तथा नास्ति भगिनी, तस्मिन् दिने एव कर्तुं शक्नुमः। तद् अहम् उक्तवती। उदाहरणार्थम् अद्य संस्कारः इदानीं सायङ्काले भवति खलु, एतद् रेकार्डिङ्ग् वयम् अत्र स्थापयितुं क्लेशः भवति। प्रायेण अद्यतन ध्वनिमुद्रणं PDFs अनन्तरं वीडियो श्वः प्रातः। आम्, अस्तु। अत्र सर्वे द्रष्टुं शक्नुवन्ति। अत्र किमपि क्लेशम् अनुभवन्ति चेत् कृपया मेल् कुर्वन्तु, नो चेत् वाट्सप् मध्ये सन्देशं स्थापयन्तु, वयं निवारयामः सर्वम्। धन्यवादः।